श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीपराभवनाम संवत्सरस्य उत्तरायणे वसन्तऋतौ चैत्रमासे शुक्लपक्षे अद्य पञ्चम्यातिथौ वासराद्वासरस्तु इन्दुवासरे अद्य दिवसनक्षत्रे कृत्तिकानक्षत्रे महानक्षत्रे उत्तराभाद्रपदानक्षत्रे मीनस्थिते श्रीसूर्ये वृषभस्थिते चन्द्रे मिथुनस्थिते देवगुरो मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सो विष्कम्भनामयोगे भवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कारसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।